जय कामाक्षि मूकपञ्चशती स्तुतिशतकम्। पाण्डित्यं परमेश्वरि स्तुतिविदौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि गुम्फनानि विगलत् गर्वाणि शर्वाणि ते स्तोतुं त्वा परिपुल्लनीलनलिन श्यामाक्षि कामाक्षि माम् वाचालीकुरुते तथापि नितरं त्वत्पादसेवादरः तापिञ्चस्तबकद्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमो मुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरमुपेयुषे कवयतां जिह्वाकुटिं जग्मुषे विश्वत्रानपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्धूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी पायांसुः परमेश्वरप्रणयिनि पादोद्भवः पांसवः कामाडम्बरपूरया शशिरुच कम्रस्मितानां त्विषा कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वति कामाक्षीति समस्तसज्जननुत कल्याणधात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षेण पराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचिप्रक्षालिता शान्तरा वामाक्षी जनमौलिभूषणमणिर्वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटेऽन्यस्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मना मानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी माराराति मनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्यः करुणाकटाक्षलहरि कामाय मे कल्पतां प्रौढध्वान्तकदम्बके कुमुदिनि पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् काळिन्दीलहरिदशां प्रकटयन् कम्रान्नभस्यद्भुतं कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषमैः स्थारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनो मनसि जप्रागल्भ्यनाडिन्धमैः कम्पातीरचरैः गणस्तनभरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलतामुपेत्य मरुतं रक्षाविधिं पुष्णति तेजस्सञ्चयपाटवेण किरणान् उष्णाद्युतिर्मुष्णति काञ्चीमध्यगतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचाञ्चयैर्भ्रमरितं मन्दस्मितैः पुष्पितम् कान्त्या पल्लवितं पदाम्बुरुहयोर्नेत्रत्विषां पत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित् कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नाकाधिराजस्तुता मोकानामपि कुर्वती सुरधुनि निकासवाग्वैभवं श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सतां
एका पुण्यपरम्परा पशुपतेः आकारिणी राजते। जातः शीतलशैलतः सुकृतिनां दृश्यपरं देहिनां। लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी। आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रति। कम्पायास्तटसीं निकापितटिनी कारुण्यपाथोमयी। ऐक्यं येन विरच्यते हरतनौ दम्भावपुंभाविके। रेखा यत्कचसीं निशेखरदशां नैसाकरी गाहते। औन्नत्यं मुहुरेति येन समहान् मेनः सखः सानुमान्। कम्पातीरविहारिणा शशरणस्तेनैव धाम्ना वयम्। अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोः बाह्वंश्च मूलं स्पृशन्। उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने। माधुर्येण गिरां गतेन मृदुना हंसाङ्गनं व्येपयन्। काञ्चीसीम्नि च कास्तिकोऽपि कविता सन्तानबीजाङ्कुरः। कण्ठं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं। कालायश्च वितस्करीं तनुरुचिं कर्णे जपे लोचने। तारुण्योष्मनकं पचं स्तनभरं जङ्घास्पृशं कुन्तलं। भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके। तन्वानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां। केदारं कविमल्लसूक्तिलहरि सस्यश्रियां शाश्वतम्। अंहो वञ्चन चञ्चु किञ्चन भजे काञ्चीपुरीमण्डनं। पर्यायच्च विपाकशासनमनेः पुष्पेशवं पौरुषम्। आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं। चूडालङ्क्रियमाणपङ्कजवने वैरागमप्रक्रिया। मुग्धस्मेरमुखिः घनस्तनतटी मूर्च्छालमध्याञ्चिता। काञ्चीसीमनिकामिनी विजयते काचिज्जगन्मोहिनी। यस्मिन्नम्भवत्कटाक्षरजनी मन्देऽपि मन्दस्मितज्योत्स्ना। संस्नपिता भवत्याभिमुखी तं प्रत्यहो देहिनम्। द्राक्षामाक्षिकमाधुरी मदभरी व्रीडाकरी वैखरी। कामाक्षि स्वयमातनोत्स्यभिसृतिं वामे क्षणे वक्षताम्। काळिन्दी जलकान्तयस्मितरुचिस्वर्वाहिनी पाधसी। प्रौढध्वान्तरुचिस्फुटाधरमहो लौहित्यसन्ध्योदये। माणिक्योपलकुण्डलां शुशुकिनी व्यामिश्रधूमश्रियः। कल्याणैकभुवः कटाक्षशुषमः कामाक्षिराजन्ति ते। कलकलरनत्काञ्ची काञ्ची विभूषणमालिका। कचभरलसच्चन्द्रा चन्द्रावतंसधर्मिणी। कविकुलगिरश्रावं स्रावं मिलत्पुलकाङ्कुरा। विरचितशिरः कम्पा कम्पातटे परिशोभते। सरसवचसां वीची नीची भवन्मधुमाधुरीं। भरितभुवना कीर्तिर्मूर्तिर्मनोभवजित्वरी। जननि मनसो योग्यं भोग्यं नृणां तव जायते। कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितम्। भ्रमरितसरित्कूलो नीलोत्पलप्रभया नतजनतमः कण्ठीतुण्डीरसीम्नि विजृम्भते। अचलतपसामेकः पाकः प्रसूनसरासना। प्रतिभटमनोहारी नारी कुलैकशिखामणिः। मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः। तरुणिमजुषा स्थापिञ्चाभस्तमः परिपन्थिनः। कुचबर्ह्णतः कुर्युर्भद्रं कुरङ्गविलोचनाः। कलितकरुणः काञ्चीभाजः कपालिमहोत्सवाः। कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः।
कुमुदसुकृतः क्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिस्थापिञ्च श्रीप्रपञ्चनचुञ्चवः पुरविजयनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतया काञ्चीलीलाविधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुर्कुरङ्घविलोचनाः कुसुमविशिखाराते रक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डः तुण्डीरमण्डलमण्डनाः सरसिजवने सन्तानानाम् अरुन्धुतशेखराः नयनसरणिर्नेधीयां सः कथानुभवन्ति मे तरुणजलदश्यामः शम्भोस्तपः फलविभ्रमाः अचरममिषं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानां लानां घतेन च मञ्जुना त्रिदशसदसामन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने चक्रं येऽहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैर्दुष्टैर्धनैरुदरं भरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नयति मयि ते किञ्चित् काञ्चीपुरिमणिदीपिके मुनिजनमनः पेटीरत्नं स्फुरत्करुणानटी विहरणकला गेहं काञ्चीपुरिमणिभूषणं जगति महतो मोहव्याधेनृणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भताम् मुनिजनमनोधाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितटः प्राग्भागायाक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचना त्रितयसरसक्रीडा सौधाङ्गणाय नमो नमः मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरी पूरं पारं भवाक्यपयोनिदेहे सुचरितफलं काञ्चीभाजो जनस्य पचेळिमं हिमशिखरिणो वंशस्येकं वतं समुपास्महे प्रणमनधिनारम्भे कम्पानदिसकितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रीतिभटमः प्रौढप्रोद्यत्कवित्वकुमुद्वतीं नयति तरसा निद्रामुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटिनिकटेचरी निहतदुरिता स्तोमा सोमार्धमुद्रितकुन्तला लितसुमनो वाचां पाञ्चायुधिपरदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु दिशणा पीढ्या जाढ्यातिरेककथं त्वया कुमुदसुषमा मैत्रीपात्रीवतंसतकुन्तलां जगति समिता स्तम्भां कम्पानदिनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतंसधर्मिणी परिमलपरिपाकोद्रेकं पयोमुचि काञ्चने शिखरिणि पुनर्द्वैधीभावं शिशिन्यरुणातपम् अपि च जनयन् कम्भोर्लक्ष्मीं मनम्भुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरधमयितुर्वामोत्सङ्गस्थलेन रसज्ञया सरसकविता भाजां काञ्चीपुरधरसीमया तटपरिसरैर्निहाराध्यैर्वचोभिरकृत्रिमैः किमिव न तुलामस्मच्चेतो महेश्वरि गाहते नयनयुगळीमास्माकीनां कथानुफले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियाम् मरकतरुचो माहेशानाघनस्तननमृताः सुकृतविभवः प्राञ्चः काञ्चीवतंस धुरन्धराः मनसि जयसः पारम्पर्यं मरन्धजरिश्रुवां कविकुलगिरां कन्धं कम्पानदितटमण्डनं मधुरललितं मत्कं चक्षुर्मनीषि मनोहरं पुरविजयनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमो लीलां नीलारविन्धविलोचनां दहनविलसत्पालां श्रीकामकोटिमुपास्महे करद्रुतलसच्चोलां कालारिचित्तहरां परां मनसि जकृपालीलां लोलालकमलिके क्षणां
कलालीलाशाला कविकुलवचः कैरववनिः शरज्योत्स्नाधार शशधरसि सुश्लाघ्यमुकुटी पुनीतेनः कम्प पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिधानुष्कमहिषी नमस्तान्नम्रेभ्यस्तनगरिमगर्वेण गुरुणा दधानेभ्यश्चूडाभरणममृतास्यन्ति शिशिरं सदा वास्तव्येभ्यः सविधभुवि कम्पाख्यसरितो यशो व्यापारेभ्यः सुकृतविभवेभ्यः रतिपतेः असूयन्ते काञ्चिन्मरकतरुचो नाकिमुकुटि कदम्बं चुम्बन्ति चरणनखचन्द्रान् सुपटलैः तमोमुद्रां विद्रावयतु मम काञ्चिनिलयना हरोत्सङ्गः श्रीमन्मणिगृहमहादीपकलिका अनाद्यन्ता काञ्चित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ति स्वयमहो गळत्कम्पाशम्प परिलसति कम्पा परिसरे सदा ढिण्ढीरश्रीः स्मितरुचिसुतुण्डीरविषयं परिष्कुर्वाणासो परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रस्तबकयतु मे काङ्क्षिततरुं दृशामैशानीनां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणीकृपणधिषणानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका पराकाञ्चीलीला परिचयवती पर्वतसुते गिरां नीली देवी गिरिसपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरे विधात्री विश्वेशां विषमसरवीरध्वजपटी सखी कम्पानद्यः परिहसितपाथो जयुगळी पुराणी पायान्नः पुरमथनसाम्राज्यपदवी दरिद्राणामध्ये धरदलिततापिञ्च सुषमाः स्तनाभोगक्लान्तास्तरुणहरिणां काङ्कितकचाः हराधीना नानाविबुधमुकुटिचुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्ते मा त्वयि मम गिरां देवि मनसो नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणात्ते कामाक्षि भ्रमरशुषमा शिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्झरपुरी सरिद्वीची नीचि करणपटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमन पुरस्तान्मम रुजां प्रचारस्ते कम्पातटविहृति सम्पादिनि दृशोः इमां याञ्छन्मूरी कुरु सपदि धूरी कुरु तमः परिपाकं मत्कं सपदि भुतलो कञ्चनयमाम् उदञ्चन्ति काञ्चीनगरनिलये त्वत्करुणया समृद्धा वाग्धाटी परिहसितमाध्वीकवयताम् उपाधत्ते मारा प्रतिभटजटा जूटमुकुटि कुटीरोल्लासिन्यः शतमकतटिन्या जयपटीम् श्रियं विद्यां दद्या जननि नमतां कीर्तिममितां सुपुत्रान् प्राधत्ते तव झटिति कामाक्षि करुणा त्रिलोक्यामाधिक्यं त्रिपुरपरिपन्थिः प्रणयिनी प्रणामस्त्वत्पादे शमितदुरिते किं न कुरुते मनस्तम्भं स्तम्भं गमयदुपकम्पं प्रणमतां सदालोलं नीलं चिकुरजितलोलं भनिकरं गिरां दोरं स्मेरं धृतशशिकिशोरं पशुपतेः
दृशां भोग्यं योग्यं तुहिनगिरिभाग्यं विजयते घनश्यामान् कामान्तकमहिषि कामाक्षि मधुरान् दृशां पातानेतान् अमृतजलसेतान् अनुपमान् भवोत्पाते भीते मयि वितरनाथे दृढभवन् मनस्सोके मोके हिमगिरिपताके करुणया नतानां मन्धानां भवनिगलबन्धाकुलधियां महान्ध्यां वृन्दानामभिलषति सन्तानलतिकां चरन्तीं कम्पायस्तटभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यां स्मरमथनजीवातु कलिकां पराविद्या हृद्याश्रितमदनविद्यामरकथा प्रभानीला परवसितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहन्ताख्यामत्कं कबलयति या हन्तहरणी हठात् संविद्रूपं हरमहिषिसस्यन् कुरमसौ कटाक्षव्याक्षेपा प्रकटहरिपाषाणपटलैः इमामुच्चैरुच्चाटय झटिति कामाक्षि कृपया भूदेवामोकेव तव पतति यस्मिन् क्षणमसौ कटाक्षः कामाक्षि प्रकटजडिमक्षोधपटिमा कथंकारं नास्मै करमुकुलचूडालमुकुटा नमो वाकं ब्रूयिर्नमुचि परिपन्थि प्रभृतयः प्रतीचिं पश्यामः प्रकटरुचिनिवारकमणि प्रभासदृचीनां प्रदलितषडाधारकमलां चरन्तीं शौशुम्ने फदि परपदेन्दु प्रविघलत् सुधार्द्रां कामाक्षी परिणतपरञ्ज्योतिहृदयां जम्भाराति प्रभृतिमुकुटिः पादयोः पीठयन्ति गुम्फान् वाचां कविजनकृतान् स्वैरमारामयन्ति शम्पालक्ष्मीं मणिघनरुचां पाटलैः प्रापयन्तीं कम्पातीरे कविपरिषदां जृम्भते भाग्यसीमा चन्द्रान् पीढां चतुरवधनां चञ्चलापाङ्गलीलां कुन्दस्मेरां कुचभरनतां कुन्तलोद्धूतभृङ्गां माराराथिर्मदनशिखिनं मांसलं दीपयन्ति कामाक्षीं तां कविकुलगिरां कल्पवल्लीमुपासे कालाम्भोदप्रकरशुषमां कान्तिभिस्तर्जयन्ति कल्याणानामुदयसरणिं कल्पवल्ली कवीनां कन्दर्पारिः प्रियसहचरि कल्मषाणां निहन्त्री काञ्चीदेशं तिलकयतु सा कापि कारुण्यसीमा ऊरीकुर्वन् उरसिजतटे चातुरिम्भोदराणां पादोजानां नयनयुगले पारिपन्थ्यं वितन्वन् कम्पातीरे विहरति रुचा मोहयन्मेघशैलीं कोकद्वेषं शिरसि कलयन् कोऽपि विद्या विशेषः काञ्चीलीला परिचयवती कापि तापिञ्चलक्ष्मीः झाड्यारण्ये हुतवहसिकां जन्मभूमिः कृपायाः मा कन्दश्रीमधुरकविता चातुरी कोकिलानां मार्गे भूयोन्मम नयनयोर्मान्मधी कापि विद्या सेतुर्मातर्मरकतमयो भक्तिभाजां भवाब्धौ लीलालोला कुवलयमयी मान्मधी वैजयन्ती काञ्चीभूषा पशुपतिदृशां कापि कालाञ्जनाली मत्कं दुःखं शिथिलयतु ते मञ्जुळापाङ्गमाला व्यावृण्वाणः कुवलयधळा प्रक्रिया वैरमुद्रां व्याकुर्वाणा मनसि च महाराजसाम्राज्यलक्ष्मीं काञ्चीलीला विहृतिरसिके काङ्क्षितन्नः क्रियांसुः बन्धच्छेदे तव नियमिमां बद्धदीक्षा कटाक्षः
कालाम्भोदेशिशिरुचिधलं कैतकं दर्शयन्ती मध्ये मधुलिहां मालिकां राजयन्ती हंसारावं विकचकमले मञ्जुमुल्लासयन्ती कम्पातीरे विलसति नवा कापि कारुण्यलक्ष्मीः चित्रं चित्रं निजमृदुतया भत्सयन् पल्लवालीं पुंसां कामान् भुवि च नियतं पूरयन् पुण्यभाजां जातः शैलान्नतु जलनिधे स्वैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवं कोऽपि चिन्तामणिर्मेः ताम्राम्भोजं जलदनिकटे तत्र बन्धूकपुष्पं तस्मिन् मल्लीकुसुमसुषमां तत्र वीणानिनादं व्यावृण्वाणः सुकृतलहरी कापि काञ्चीनगर्यां मैसानीसा कलयति तराम् ऐन्द्रजालं विलासम् आहारांशं त्रिदशसदसाम् आश्रये चातकानाम् आकाशोपर्यपि च कलयन् आलयं तुङ्गमेशं कम्पातीरे विहरति तरां कामधेनुः कवीनां मन्दस्मेरो मदननिगमा प्रक्रिया सम्प्रदायः आर्द्रीभूतैः अविरलकृपैः आतलीलाविलासैः आस्थापूर्णैः अधिकचपलैः आञ्चिताम्भोजशिल्पैः कान्तैर्लक्ष्मी ललितभुवनैः कान्तिकैवल्यसारैः काश्मल्यानः कबलयतु सा कामकोटिकटाक्षैः आदुन्वन्त्यैतरलनयनैः आङ्घ्रिं वैजयन्तीम् आनन्दिन्यै निजपदजुषाम् आत्तकाञ्चीपुरायै आस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्यै धूरं वाचं त्रिदशसदसां दुःखसिन्धोस्तरित्रं मोहक्ष्वेलाक्षितिरुहवने क्रूरधारं कुठारं कम्पातीरे प्रणयकविभिर्वर्णितोद्यच्चरित्रं सान्त्यै सेव्ये सकलविपदां शाङ्करं त्वत्कळत्रम् खण्डीकृत्य प्रकृतिकुटिलं कल्मषं प्रातिभश्री शुण्ढीरत्वं निजपदजुषां शून्यतन्त्रं दिशन्ति तुण्डीराख्ये महति विषये स्वर्णवृष्टिप्रधात्री चण्डीदेवी कलयति रतिं चन्द्रचूडालचूडे येन ख्यातो भवति स गृही पौरुषो मेरुधन्वा यदृक्कोणे मदननिगमा प्रभवं भोभवीति यत्प्रीत्यैव त्रिजगदधिपो जृम्भते कम्पचानः कम्पातीरे स जयति महन् कश्चिदो भोजो विशेषः धन्या धन्या गतिरिह गिरां देवी कामाक्षि यन्मे निन्द्यान् विन्द्यत्सपदि जडतां कल्मषादुन्मिषन्ति साध्वी माध्वी रसमधुरतां भञ्जनी मञ्जुरीतिः वाणी वेणी झटिति वृणतां स्वर्धुनी स्पर्धिनी मां यस्या वाटी हृदयकमलं कौसुमी योगभाजां यस्यः पेटी सततशिशिरश्रीकरैर्माकरन्धैः यस्यः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमयी साधयेत् काङ्क्षितानि एका माता सकलजगतां येयुषी ध्यानमुद्रा एकां राधीश्वरचरणयोः एकतानासमिन्धे ताटङ्कोद्यन्मणिघणरुचा ताम्रकर्णप्रदेशा तारुण्यस्त्रीस्तबकितरुचा तापसी कापि बाला धन्ता धन्ती प्रकटनकरी दन्तभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मध्नति मन्दहासैः अङ्कुराभ्यां मनसि जतरो अङ्कितोरः कुचाभ्याः अन्तः काञ्ची स्फुरति जगतामादिमा कापि माता त्र्यम्बककुटुम्बिनी त्रिपुरसुन्दरीमिन्दिरां पुलिन्दपतिसुन्दरीं त्रिपुरभैरवी भारतीं
मतङ्गकुलनायिकां महिषमर्दनी मातृकां भणन्ति विबुधोत्तमाः विहृतिमेव कामाक्षि ते। महामुनिमनोनटी महितरम्यकम्पातटी कुटीरकविहारिणी कुटिलबोधसंहारिणी सदा भवतु कामिनी सकलदेहिनां स्वामिनी कृपातिशयकिङ्करी मम विभातु मे शाङ्करी। जडः प्रकृतिनिर्धना जनविलोचना रुन्धुधाः नराजननि वीक्षणां क्षणमवाप्य कामाक्षि ते। वचस्सु मधुमाधुरीं प्रकटयन्ति पौरन्दरी विभूतिषु विडम्बनां वपुषि मान्मधी प्रक्रियां। घनस्तनतटस्फुटस्फुरितकञ्चुळी चञ्चुळीकृता त्रिपुरशासना सुजनशीलितोपासना दृशो सरणिमश्नुते मम कदानु काञ्चीपुरे परा परमयोगिनां मनसि चित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीत काञ्चीपुरे निरूढकरुणाझरी निखिललोकरक्षाकरी मनःपदधवीयसी मदनशासनप्रेयसी महागुणगरीयसी मम दृशोऽस्तु नेदीयसी। धनेन न रमामहे खलजनान्न न सेवामहे न चापलमयामहे भवभयान्न न धूयामहे। स्थिरां तनुमहेतरां मनसि किञ्च काञ्चीरता स्मरान्तककुटुम्बिनी चरणपल्लवोपासनाम्। स्फुरः परिजनः वपुर्मनसि जाय वैरायते त्रिविष्टपनितम्भिनी कुचतटी च कीळीगिरिः गिरस्सुरभयो वयस्तरुणिमाधरिद्रस्य वा कटाक्षशरणौ क्षणं निपतितस्य कामाक्षि ते। पवित्रय जगत्त्रयी विबुधबोधजीवातुभिः पुरत्रयविमर्दिनः पुलककञ्चुळीधायिभिः भवक्षयविचक्षणैर्व्यसनमोक्षणैर्वीक्षणैः निरीक्षरशिरोमणिं करुणयैव कामाक्षि मां। कदा कलितकेळनाः करुणयैव काञ्चीपुरे कलायमुकुलद्विषाः शुभकदम्बपूर्वाङ्कुराः पयोधरभरालसाः कविजनेषु ते बन्धुराः पचेळिमकृपारसः परिपतन्ति मार्गे दृशोः असोध्यमचलोद्भवं हृदयनन्दनं देहिनाम् अनर्घमधिकाञ्चिं तत्किमपि रत्नमुद्योद्यते। अनेन समलङ्कृता जयति शङ्कराङ्कस्थली कदास्य मम मानसं प्रजति पेटिका विभ्रमम् परामृतझरी प्लुता जयति नित्यमन्तश्चरी नृणामपि बहिश्चरी परमसंविधेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहं महम्मतिः मनसि भातु माहेश्वरी तमो विपिनधाविनं सततमेव काञ्चीपुरे विहाररसिका परा रमसंविदुर्विरूहे कटाक्षनिगलैर्दृढं हृदयदुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरिसीमन्तिनी त्वमेव सति चण्डिका त्वमसि देवी चामुण्डिका त्वमेव परमातृका त्वमसि योगिनी रूपिणी त्वमेव किल साम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिगजदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालनी प्रातिभा प्रधात्री परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनी त्रिपदसंज्ञनी त्रिक्षणे त्रिशक्तिमयि वीक्षणं मयि निधेहि कामाक्षि ते मनोमधुकरोत्सवं विदधति मनीषाजुषां स्वयं प्रभव वैखरी विपिनविधिकालम्बिनी अहो शिशिरिता कृपा मधुरशासनकम्पातटे चराचरविधायिनी चरति कापि चिन्मञ्जरी कलावति कलाधृतो मुकुटसीम्नि लीलावती स्पृहावति महेश्वरी भुवनमोहने भास्वती प्रभावति रमे सदा महितरूपशोभावती त्वरावति परे सतां गुरुकृपाम्बुधारावती
त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणाद्रया तदपि रक्षणं नीयते त्वयैव करकोपया नयनपावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते चराचरजगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दशदिशां निसाहर्मयीं परां सततसन्मयीं परमचिन्मयीं शीलये जया जगदम्बिके हरकुटुम्बिनि नेत्ररुचा जितशरदम्बुजे घनविडम्बिनी केशरुचा परमवलम्बनं कुरु सदा पररूपधरे मम गतसंविधो जडिमडम्बरं ताण्डाविनः भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनकम्पातीरगेः नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयी पाशच्छेदहस्ते नमस्ते क्वणत्काञ्ची काञ्चीपुरमणिविपञ्चि लयझरी शिरः कम्पा कम्पा वसतिरनुकम्पा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटनसाक्षी विहरतां समरविजयकोटि साधकानन्दधाटी मृदुगुणपरिपेटी मुख्यकादम्भवाटी मुनिसुतपरिपाटी मोहिता जाण्डकोटि परमशिववधूटी पातु मां कामकोटि इमां परवरप्रधां प्रकृतिं पेशलं पावनं परापरचिदाकृति प्रकटनप्रदीपायितं स्तवं पठद नित्यदा मनसि भावयन्नम्बिकां जपैरलमलं मुखैः अधिकदेहसंशोषणैः ఓం శ్రీ కామాక్షి దేవే నమః. మూక పంచశతిలోని స్తుతి శతకం 102 శ్లోకాలు. జై కామాక్షి. ఓం శ్రీమాత్రే నమః.